ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारम् अस्माभिः फाल्गुनमासे कृष्णपक्षे त्रयोदश्यां गुरुवासरे एतदनुसारं मार्चमासस्य 27तमे दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां श्रीमच्छङ्कराचार्याणां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं वयम् अस्माकं जीवनं मङ्गलं भवेत् तदर्थं मङ्गलाचरणपूर्वकं विवेकचूडामणिरिति ग्रन्थस्य आश्रयं कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः विवेकचूडामणौ ध्यानसाधनाप्रकरणे अस्मान् प्रेरयन्ति। अत्र 55-अधिक-200तमः श्लोकः वर्तमाने। तस्य श्लोकस्य वयं चर्चां कुर्मः। सः श्लोकः किं कथयति तद्वयं शृण्मः। श्लोकाः वदन्ति, लोकाः वदन्ति इति सर्वेपि शृण्वन्ति, किन्तु श्लोकाः वदन्ति तदपि श्रोतव्यम्। लोकानां श्रवणं न भविष्यति चेत् चलिष्यति, किन्तु यदि श्लोकानां श्रवणं न करिष्यामः चेत् आत्मकल्याणं न भविष्यति। अत्र भगवत्पादाः कथयन्ति षड्भिरुर्मिभिर्योगी योगिरुद्भावितं न करणैर्विभावितं बुद्ध्यवेद्यमनवद्यमस्ति यद् ब्रह्मतत्त्वमसि भावयात्मनि। तर्हि अत्र अस्माभिः ज्ञातं षड् ऊर्मयः सन्ति। एतासु ऊर्मिषु न कोऽपि विजयं प्राप्नोति। तेन कारणेन दुःखस्य अनुभवः भवति। वस्तुतः सुखस्य दुःखस्य न कोऽपि दाता
परो ददातीति कुबुद्धिरेषा अहं करोमीति वृथाभिमानः स्वकर्मसूत्रे ग्रथितो हि लोकः। अत्र भगवत्पादाः कथयन्ति, हे ब्रह्मन्, यत् परं सत्यमस्ति तत्सत्यम् एतेभ्यः दुःखेभ्यः बाधितं न भवति वा एतैर्दुःखैर्बाधितं न भवति। यः मनुष्यः दुःखैः बाधितः न भवति सः तत्त्वज्ञः अस्ति यश्च बुद्धेः परं गतः। श्रीमद्भागवत महापुराणेऽपि आगच्छति, द्वाविमौ सुखमेधेते क्लिश्यत्यन्तरितो जनः। द्वाविमौ सुखमेधेते यश्च बुद्धेः परं गतः। तद्वद् अत्र उक्तं, यः दुःखैः अतीतः भवति। कदा अतीतः भवति अर्थात दुःखानाम् अनुभवः कदा न भवति? तर्हि दुःखानाम् अनुभवः तदा न भवति यदा ब्रह्मतत्त्वस्य परिचयः भवति, यदा आत्मतत्त्वस्य परिचयः भवति। तदा मनुष्यः दुःखैः दुःखेभ्यः बाधितः न भवति, पराजितः न भवति। कदाचित् कदाचित् तादृशं भवति यत् दुःखानां विजयः भवति, अस्माकं पराजयः भवति। भगवत्पादाः कथयन्ति, दुःखैः तस्यैव पराजयः भवति यस्य स्वस्मिन् शासनं नास्ति, अर्थात् मम शासनं मयि नास्ति चेद् अहं दुःखैः पराजितः भवामि। किन्तु यदि मम उपरि मम शासनम् अस्ति चेत् दुःखानां प्रभावः मयि न पतति। अत्र भगवत्पादाः कथयन्ति, तदर्थं किं कर्तव्यं? ब्रह्मतत्त्वमसि भावयात्मनि। आत्मनि ब्रह्मतत्त्वस्य भावना कर्तव्या, चिन्तनं कर्तव्यं, मननं कर्तव्यं, निदिध्यासनं च कर्तव्यं। तर्हि एवं प्रकारेण योगिनः ध्यानं कुर्वन्ति, ध्यानरताः भवन्ति। यः प्रतिदिनं ध्यानं करोति सः कदापि दुःखैः पराजितः न भवति। एवं च षडूर्मीणाम् अपि तस्मिन् प्रभावः न पतति। अर्थात् केचन जनाः तादृशाः सन्ति, यदा ते बुभुक्षिताः भवन्ति, यावत् कालपर्यन्तं भोजनं न लभ्यते तावत् कालपर्यन्तं ते उद्विग्नाः भवन्ति। यावत् भोजनं न लभ्यते तावत् ते कोलाहलं कुर्वन्ति। एतस्य अर्थः भवति, भोजने विजयः न प्राप्तः इति कृत्वा सः व्यथितः भवति। तद्वत् शोकग्रस्तः मोहग्रस्तः अपि जीवः जनः तादृशमेव करोति। तद्वत् वृद्धावस्था आगच्छति वा आगमिष्यति इति निश्चितमस्ति इति कृत्वा तत्रापि शोकः न कर्तव्यः। बाल्यावस्थायां तु मम कीदृशं सौन्दर्यमासीत्, इदानीं तु मम तत् सौन्दर्यं गतं। सर्वेषामपि सौन्दर्यं गमिष्यति। एकः ईश्वरः एव तादृशः अस्ति यस्य सौन्दर्यं सदा सर्वदा तिष्ठति। अस्माकं सौन्दर्यं चिरन्तनं नास्ति। एवं च मृत्युः आगमिष्यति इत्यपि निश्चितं वर्तते। यावत् कालपर्यन्तं जीवनमस्ति तावत् कालपर्यन्तं सुखपूर्वकम् आनन्दपूर्वकं जीवनं यापनीयं। ब्रह्मतत्त्वस्य चिन्तनं कृत्वा कृत्वा अस्माभिः जीवनं यापनीयं। मृत्युः तु निश्चितः वर्तते। कारणम् अन्तिमं सत्यम् अस्ति। मृत्युः अन्तिमं सत्यम् अस्ति। किन्तु मृत्योः यः न बिभेति स एव जीवति। एवं च मृत्योः भयात् कः मोचयति? शास्त्रं मोचयति, सद्गुरुः मोचयति इति कृत्वा उपनिषत्सु उक्तं वर्तते, आचार्यो वै मृत्युः। आचार्यः अर्थात् गुरुः मृत्युः अस्ति। किमर्थं? मृत्योः भयात् सः मोचयति, मुक्तं करोति।
अतः अत्र उक्तं योगिनः सततं ध्यायन्ति। ध्यानावस्था साधनावस्था येषां प्रतिदिनं वर्तते ते कदापि क्षुत्पीडिताः न भवति, जलपीडिताः अर्थात् पिपासापीडिताः न भवन्ति, शोकग्रस्ताः न भवन्ति, मोहग्रस्ताः न भवन्ति, जरावस्था आगमिष्यति तेन अत्र जरावस्थायाः अपि प्रभावः न पतति, एवं च मृत्योः अपि सः न बिभेति, ते न बिभ्यति। तर्हि एवं प्रकारेण ये योगिनः सन्ति ते प्रतिदिनं साधनां कुर्वन्ति, ध्यानं कुर्वन्ति। ध्यानशब्दस्य बहवः अर्थाः भवन्ति, तेषु अर्थः एकः भवति यद् ब्रह्ममुहूर्ते जागरणं कृत्वा नेत्रे निमील्ये सुखासने पद्मासने स्थित्वा ब्रह्मतत्त्वस्य चिन्तनं नाम ध्यानम्। शास्त्राणां ये केचन विषयाः सन्ति तेषां सर्वेषां विषयाणां स्मरणम् अर्थात् ज्ञानं, किन्तु सम्पूर्णस्य जगतः विस्मरणं नाम ध्यानं। जगद्विस्मृतिः अर्थात् ध्यानं। तर्हि ध्यानं कर्तव्यम् अर्थात् किं? जगद्विस्मर्तव्यम्। जगतः स्मरणेन एव दुःखानि समुत्पद्यन्ते। अतः दुःखानाम् अस्मासु प्रभावः न पतेत्, तदर्थं ध्यानम्। अतः योगिनः ध्यानं कुर्वन्ति, ध्यायन्ति। एवं च एते षड्शत्रवः सन्ति। के षड्शत्रवः सन्ति? तर्हि बुभुक्षा, भोक्तुम् इच्छा एकः शत्रुः, पातुम् इच्छा पिपासा इति द्वितीयः शत्रुः, शोकः तृतीयः शत्रुः, मोहः चतुर्थः शत्रुः, जरावस्था वृद्धावस्था इति पंचमः शत्रुः, एवं च मृत्युः षष्ठः शत्रुः। एवं प्रकारेण एतैः शत्रुभिः यः न बिभेति स शान्तः अस्ति इति उक्तम्। कः मनुष्यः शान्तः? तर्हि एतेभ्यः दुःखेभ्यः भयं नानुभवति सः शान्तः। शान्तेन मनसा ज्ञानशक्तिः प्रकटिता भवति। यदि वयं विचारयामः मम ज्ञानशक्तिः प्रज्वलिता भवतु, मम ज्ञानशक्तिः उत्कृष्टा भवतु, तर्हि ज्ञानशक्तिः कदा उत्कृष्टा भवति? ज्ञानशक्तिः कदा प्रज्वलिता भवति? तर्हि अत्र उक्तं वर्तते भगवत्पादैः, यस्य मनः शान्तं भवति तस्य ज्ञानशक्तिः प्रज्वलिता भवति। मनसः शान्तिः अस्माभिः कदाचित् कस्मैचित् तथा उच्यते यद् एतस्य मनः कदापि शान्तं न भवति, कदापि शान्तं न भवति, सदा सर्वदा उद्विग्नः एव भवति। यत्र उद्विग्नता वर्तते तत्र ज्ञानं नास्ति। मनः यदि शान्तम् अस्ति चेत् ज्ञानशक्तिः प्रदीप्ता भवति। अत्र भगवत्पादे उक्तं वर्तते। एवं च यदा ज्ञानशक्तिः प्रदीप्ता भवति तस्मिन् समये तस्य अनन्तब्रह्मणः परमसत्यस्य स्वरूपं किं तद् ज्ञातुम् एकः अवसरः तदानीं लभ्यते। ब्रह्मतत्त्वस्य आत्मतत्त्वस्य अनुभवः कर्तव्यः अस्ति चेत् कदा कर्तुं शक्यते? यदा ज्ञानशक्तिः प्रज्वलिता भवेत्। ज्ञानशक्तिः कदा प्रज्वलिता भवति? यदा मनः शान्तं भवति। मनः शान्तं कदा भवति? यदा एतेषां षट्शत्रूणाम् अस्मासु प्रभावः न पतति, अथवा एतेभ्यः शत्रुभ्यः भीतिर्न भवति, तदानीम् एतत् सर्वं भवति। तर्हि ब्रह्मतत्त्वं
सत्यम अस्ति, बुद्ध्या ब्रह्मतत्त्वं ज्ञातुं न शक्यते। कारणं ब्रह्मतत्त्वम् अनवद्यम् अस्ति। अनवद्यम् अर्थात निर्दोषं, दोषरहितं, गुणसहितं यत् तत्त्वं ब्रह्मतत्त्वम् इति कृत्वा उक्तं ब्रह्म सत्यं। ब्रह्म सत्यम् अस्ति। ब्रह्म शब्दस्य रूपाणि नपुंसकलिङ्गे भवन्ति। मूल शब्दः अस्ति ब्रह्मन्। ब्रह्म ब्रह्मणि ब्रह्माणि, ब्रह्म ब्रह्मणि ब्रह्माणि, एवं प्रकारेण रूपाणि भवन्ति। तर्हि ब्रह्म तत्त्वं, ब्रह्म शब्दः नपुंसकलिङ्गे वर्तते, एवं च अत्र तत्त्वम्, अयं शब्दः अपि नपुंसकलिङ्गे, किन्तु अकारान्त नपुंसकलिङ्गः। यथा ज्ञान शब्दस्य रूपाणि, ज्ञानं ज्ञाने ज्ञानानि, तत्त्वं तत्त्वे तत्त्वानि। संस्कृतभाषायाः विकासः कर्तव्यः अस्ति, संस्कृतभाषायां नैपुण्यं प्राप्तव्यमस्ति चेत् शब्दरूपाणां धातुरूपाणां ज्ञानं परमावश्यकं। तावत्कालपर्यन्तं संस्कृतभाषायां प्रवेशः न भवति। भावसृष्टिः भवति, भाषासृष्टिः न भवति। किन्तु भावानां प्रतिपादनं कर्तव्यमस्ति चेत् भाषा तु आवश्यकी वर्तते। तर्हि अस्माकं भाषा विकसिता भवेत्, तदर्थं शब्दरूपाणां धातुरूपाणाम् अभ्यासः कर्तव्यः। भगवत्पादाः श्रीमच्छङ्कराचार्याः एतस्य परमसत्यस्य ज्ञानं यच्छन्ति। एतस्य चिन्तनं कर्तव्यं। मनुष्यः कीदृशः भवति? तर्हि शास्त्रेषु उक्तं वर्तते, मनुष्यः यस्य विषयस्य चिन्तनं करोति सः मनुष्यः तादृशः भवति। ध्यायतो विषयान् पुंसः संगस्तेषूपजायते, संगात् संजायते कामः, कामात् क्रोधो विजायते, क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशो, बुद्धिनाशात् प्रणश्यति। मनुष्यः यस्य विषयस्य ध्यानं करोति, चिन्तनं करोति, मननं करोति, अग्रे गत्वा सः मनुष्यः तादृशः भवति। अर्थात यः कोऽपि जनः पृच्छति यत् मनुष्यः कीदृशः, कः मनुष्यः कीदृशः अस्ति, तर्हि तस्य उत्तरं वर्तते, यः मनुष्यः यस्य विषयस्य चिन्तनं करोति, यः मनुष्यः यस्मिन् क्षेत्रे अस्ति तत्सदृशः वर्तते। अत्र भगवत्पादैः तथा उक्तमस्ति। इतः परम् अग्रे विवेकचूडामणौ सप्तपञ्चाशदधिकद्विशततमः श्लोकः। भ्रान्तिकल्पितजगत्कलाश्रयं स्वाश्रयं च सदसद्विलक्षणं निष्कलं निरुपमानवद्धियत् ब्रह्मतत्त्वमसि भावयात्मनि। पुनरेकवारमत्र भगवत्पादाः कथयन्ति। पदच्छेदपूर्वकम् एतस्य श्लोकस्य अनुसन्धानं कुर्मः। भ्रान्तिकल्पितजगत् कलाश्रयं स्वाश्रयं च सत् असद् विलक्षणं निष्कलं निरुपमानवत् हि यत् ब्रह्म आत्मनि भावय ब्रह्म तत्त्वम् असि भावय आत्मनि इति पदच्छेदः। कस्यापि श्लोकस्य अर्थः कर्तव्यः अस्ति वा कस्यापि श्लोकस्य व्याख्या कर्तव्या अस्ति चेत् तदर्थं शास्त्रेषु 6 सोपानानि दत्तानि सन्ति। पदच्छेदः, पदार्थोक्तिः, विग्रहो वाक्ययोजना, आक्षेपश्च समाधानं, व्याख्यानं 6विधं स्मृतम्। एतस्य श्लोकस्य ज्ञानं भवति चेत् कस्यापि श्लोकस्य व्याख्यां कर्तुं शक्यते। अत्र पुनः किं कथयति अयं श्लोकः? एतस्मिन् श्लोके अपि सिद्धान्तः एकः एव वर्तते, यद् ब्रह्मतत्त्वस्य चिन्तनं कुरु, तव आत्मनि एव ब्रह्मतत्त्वम् अस्ति, तत् त्वम् असि
इत्यस्य चिन्तनं कुरु। किन्तु अत्र व्यतिरेकः अपि दर्शितः, अन्वयः अपि दर्शितः। तर्हि अग्रिमेषु त्रिषु वाक्येषु व्यतिरेकः अस्ति। चतुर्थे वाक्ये चतुर्थे चरणे अन्वयः अस्ति। ब्रह्मतत्त्वस्य चिन्तनम् इति अन्वयः। किन्तु चिन्तने बाधकतत्त्वं किम् अस्ति? तस्य व्यतिरेकः। किं कर्तव्यं? तर्हि यत् जगत् अस्ति तत् जगत् परमात्मना एव निर्मितम् अस्ति। किन्तु एतस्मिन् जगति मनुष्यः कदाचित् कदाचित् कुत्रचित् कुत्रचित् भ्रान्तः भवति, भ्रमितः भवति। किमर्थं? तस्य कल्पना जगत् भिन्नमस्ति इति कृत्वा भ्रान्तः भवति। जगत् द्विविधं वर्तते। परमात्मना निर्मितं जगत्, अस्माभिः कल्पनया सृष्टं जगत्। एकं जगत् भवति अस्माकं कल्पनायाः, अर्थात् कल्पितं जगत्, काल्पनिकं जगत्। एवं च द्वितीयं जगत् भवति परमात्मना यत् सृष्टं तत् जगत्। द्वयोः अपि जगतोः भ्रमः अत्र दर्शितः भगवत्पादैः। परमात्मना यत् सृष्टं जगत्, तस्य जगतः अपि अधिकः विचारः न कर्तव्यः। एवं च अस्माकं यत् काल्पनिकं जगत् भवति, तस्य जगतः अपि अधिकः विचारः न कर्तव्यः, तस्य चिन्तनं न कर्तव्यं। किमर्थं? जगत् भ्रान्तम् अस्ति, भ्रमितम् अस्ति। भ्रमनिवारणाय शास्त्राणि सन्ति। यदि शास्त्राणाम् आश्रयः क्रियते चेत् मनुष्यः भ्रमितः न भवति। कारणम् अत्र मार्गदर्शनं वर्तते। शास्त्राणि मार्गदर्शनं कुर्वन्ति, सद्गुरवः मार्गदर्शनं कुर्वन्ति। अर्थात् मार्गदर्शनं नाम किं? तर्हि ये मार्गे मिलन्ति एवं च ये दर्शनयोग्याः सन्ति ते मार्गदर्शकाः सन्ति। ते यत्किमपि वदन्ति तद् मार्गदर्शनं भवति। बहु महत्त्वपूर्णः शब्दः वर्तते मार्गदर्शनं। मार्गं दर्शयन्ति ते मार्गदर्शकाः। येनास्य पितरो याता येन याता पितामहः। तव पूर्वजाः केन मार्गेण याताः? अत्र पूर्वजाः नाम अस्माकं ऋषयः मुनयः। अस्माकं ऋषयः मुनयः केन मार्गेण याताः अर्थात् गताः? तेन मार्गेण अस्माभिः गन्तव्यम् इति मार्गदर्शनं। कः करोति मार्गदर्शनं? कश्चित् समर्थः सद्गुरुः मार्गदर्शनं करोति। यथा अत्र भगवत्पादाः श्रीमच्छङ्कराचार्याः अस्माकं सर्वेषामपि मार्गदर्शनं कुर्वन्तः सन्ति, अर्थात् मार्गदर्शनं कुर्वन्ति। अतः भगवत्पादाः अस्माकं मार्गदर्शकाः। मार्गं दर्शयन्ति ते मार्गदर्शकाः। एवं च मार्गे येषां दर्शनं भवति एवं च ये दर्शनयोग्याः सन्ति ते मार्गदर्शकाः। अत्र भगवत्पादाः कथयन्ति त्वया कल्पितं यत् जगत् अस्ति तद् भ्रान्तम् अस्ति। तस्य जगतः विचारः न कर्तव्यः। यदि विचारः कर्तव्यः अस्ति चेत् परमात्मना यत् सृष्टम् अस्ति तस्य जगतः विचारः कर्तव्यः। कारणं यदि जगतः विचारः करिष्यते चेत् जगदीशस्यापि विचारः भविष्यति। भवतु अद्य जगतः विचारः भवति, श्वः जगदीशस्यापि विचारो भविष्यति। जगदीशस्य नाम ईश्वरस्य, विभोः, परमात्मनः, भगवतः, ब्रह्मणः, एतेषां विचारः कर्तव्यः। एतत् तत्त्वमस्ति यत् तत्त्वं चिन्तनयोग्यमस्ति, मननयोग्यमस्ति। परमात्मनः आधारः वर्तते जगत्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा दैवं चैवात्र पंचमम्। श्रीमद्भगवद्गीतायाम् 18 तत्र अयं श्लोकः। अधिष्ठानम् अर्थात् निवासस्थानम्, आधारः, परमात्मनः आधारः। शास्त्रेषु
बहुभिः श्रोतृभिः अयं प्रश्नः पृष्टः वर्तते यत् परमात्मना किमर्थं जगत् निर्मितं। तर्हि तत्र तत्र उत्तरं दत्तं वर्तते यत् परमात्मना जगत् निर्मितं किमर्थं। तर्हि क्रीडां कर्तुम् एकाकी रमते बुधः इति आगच्छति। परमात्मा एकोऽहं बहुस्यां प्रजायै इति उपनिषदि यथा उक्तं वर्तते तद्वद् एकः एव परमात्मा आसीत्, किन्तु तेन विचारितम् इदानीम् एकेन न चलिष्यति, मया अनेकानि रूपाणि धर्तव्यानि सन्ति। तस्मिन् समये परमात्मना जगत् निर्मितं। पुराणेषु उक्तं वर्तते जगत् अर्थात् किम्? सावधानेन श्रोतव्यं। जगत् अर्थात् किम्? जगत् शब्दस्य का व्याख्या? तर्हि शृण्वन्तु ध्यानेन। यदि कश्चित् पृच्छति जगत् अर्थात् किम्, तर्हि उत्तरं देयं जगत् अर्थात् परमात्मनः क्रीडास्थली, परमात्मनः लीलास्थली अर्थात् जगत्। सः परमात्मा क्रीडितुम् आगच्छति। किमर्थं भगवान् श्रीरामः अयोध्याम् आगतः? किमर्थं भगवान् श्रीकृष्णः मथुरायाम् अवतरितः, गोकुलं गतः, द्वारिकायां पुनः स्थितः, एवं च सर्वत्र भ्रमणं कृत्वा यः कोऽपि रामः भवतु वा परशुरामः भवतु वा बलरामः भवतु वा श्रीकृष्णः भवतु, एते सर्वेपि आगत्य एकस्मिन् स्थाने न स्थिताः। एतेषां परिभ्रमणमासीत्। भगवत्पादाः श्रीमच्छङ्कराचार्याः अपि एकस्मिन् स्थाने न स्थिताः, परिभ्रमणमासीत्। आचार्यचरणाः श्रीमद्वल्लभाचार्याः अपि एकस्मिन् स्थाने न स्थिताः, तेषामपि परिभ्रमणमासीत्। किमर्थं? परमात्मनः क्रीडास्थली अस्ति इति कृत्वा क्रीडास्थल्याः अपि दर्शनम् आवश्यकं। यत् कीदृशं परमात्मना जगत् सृष्टमस्ति तदपि द्रष्टव्यं भवति। कश्चित् उत्तमः मनुष्यः किमपि उत्तमं कार्यं करोति चेत् अस्माभिः द्रष्टुं गम्यते यदनेन उत्तमं कार्यं कृतं। यथा इदानीम् अयोध्यायां श्रीराममन्दिरं बहु अद्भुतं निर्मितमस्ति। तर्हि सर्वेपि तत्र दर्शनाय गच्छन्ति। सर्वेपि दर्शनाय न गच्छन्ति, केचन अवलोकनाय गच्छन्ति। यत् कीदृशं भव्यं विशालं मन्दिरं निर्मितमस्ति तद् द्रष्टुं गच्छन्ति। तर्हि यथा अयोध्यायां राममन्दिरं द्रष्टुं योग्यं वर्तते तद्वत् परमात्मनः क्रीडामन्दिरमस्ति। जगत् अर्थात् परमात्मनः क्रीडामन्दिरं, क्रीडायाः मन्दिरं। यथा अस्माकं गृहे विविधाः प्रकोष्ठाः भवन्ति, पुराकाले नृपाणां भवने विविधानि भवनानि आसन्। तत्र एकं भवनं भवति स्म कोपभवनं। कोपभवनं यदि कोपः भवति, क्रोधः भवति चेत् तत्र तस्मिन् भवने स्थातव्यं। कश्चित् पृच्छति कुत्र अस्ति अयं जनः? कोपभवने अस्ति। ओ, इदानीम् अर्थात् क्रुद्धः अस्ति, सः न स्मर्तव्यः, तेन सह संवादः न कर्तव्यः। एवं प्रकारेण यथा विविधेषु भवनेषु एकं भवनं भवति कोपभवनं, तद्वत् एतत् सम्पूर्णमपि भवनं परमात्मनः क्रीडाभवनं, क्रीडास्थली, लीलास्थली एतदस्ति। तर्हि तत् एकवारम् उक्तं द्विविधं जगत् अस्ति। मनुष्यस्य काल्पनिकं जगत्, परमात्मना निर्मितं जगत्। भवतु एकवारं परमात्मनः यत् जगत् अस्ति तस्य जगतः विचारः कर्तव्यः। कारणं परमात्मना उत्तमं जगत् निर्मितमस्ति। तस्य सर्जनं कीदृशमस्ति? उत्तमं वर्तते। यदि वयं वृक्षान् पश्यामः, यदि वयं खगानां पक्षिणां ध्वनिं शृण्मः, यदि वयं समुद्रतटं गत्वा समुद्रस्य ऊर्मयः सन्ति ताः ऊर्मयः पश्यामः, शृण्मः, यदि अस्माभिः पर्वतस्य दर्शनं क्रियते, नदीनां वेगः प्रवाहः अस्माभिः दृश्यते, परमात्मना ये प्राणिनः सृष्टाः सन्ति तेषां प्राणिनाम् अवलोकनं क्रियते चेत् ज्ञानं भवति यत् परमात्मना यद् निर्मितं वर्तते उत्कृष्टं निर्मितमस्ति। यः उत्तमः भवति सः सदा सर्वदा उत्तममेव कार्यं करोति। परमात्मा तु पुरुषोत्तमः वर्तते, अतः तेन उत्तमाति उत्तमं न सर्वोत्तमं कार्यं कृतमस्ति। परमात्मना यत् सृष्टं तादृशं सर्जितुं न कोऽपि समर्थः।
यदि कदाचित् भ्रमः भवति यदि एतत् सर्वं परमात्मना न सृष्टमस्ति चेदेकवारं समुद्रतटं गन्तव्यं, समुद्रं विलोक्य ज्ञानं भविष्यति। यदि एतादृशस्य समुद्रस्य सर्जनं तु कदापि मानवः कर्तुं न शक्नोति, केनचित् ईश्वरेणैव एतत् कृतं स्यात्। इयं कृतिः ईश्वरस्य वर्तते, श्रद्धा भवति। अथवा श्रीमद्भगवद्गीतायाः विभूतियोगः पठनीयः, 10मोऽध्यायः। विभूतियोगस्य पठनेन ज्ञानं भवति यत् परमात्मा परमात्मा अस्ति। यदा जगत् दृष्ट्वा आत्मदर्शनं कृत्वा ग्रन्थान् पठित्वा एका तु श्रद्धा दृढ़ा भविष्यति। सा श्रद्धा का? विभुः विभुः अस्ति, अनन्वय अलङ्कारः वर्तते। तर्हि एवं प्रकारेण ईश्वरेण निर्मितं यत् जगत्, तत् जगत् बहु उत्तमं वर्तते। अत्र भगवत्पादाः कथयन्ति जगतः साक्षिभावेन दर्शनं कर्तव्यं, जगते मार्गदर्शनं न कर्तव्यं। यद् भवान् इत्थं करोतु तदर्थम् अस्माकम् उपस्थितिः नास्ति। तदर्थं शास्त्राणि सन्ति, सद्गुरवः सन्ति। यत्र पात्रता अस्ति तत्र ते वक्ष्यन्ति, कथयिष्यन्ति, किन्तु सर्वेभ्यः उपदेशः न देयः। कारणं जगति सर्वेपि उपदेशग्रहणयोग्याः न भवन्ति। अतः अस्माभिः सावधानेन भाव्यम्। अत्र भगवत्पादाः कथयन्ति यत् भ्रमेण कल्पितं जगत्, अर्थात् भ्रमितं जगत्, एकं जगत् तादृशम् अस्ति। परमात्मनः जगत् भ्रमितुं योग्यम् अस्ति, अर्थात् भ्रमणाय वर्तते इति कृत्वा केचन देशाटनं कुर्वन्ति, विदेशयात्रां कुर्वन्ति। किमर्थम्? इदं परमात्मनः जगत् यद् दृश्यं वर्तते, किमर्थं विदेशं गच्छन्ति? इदं स्थानं परित्यज्य विदेशं गम्यते मया। श्रीमद्भागवत महापुराणे माहात्म्ये अपि उक्तं वर्तते। किन्तु अत्र विदेशं नाम विशिष्टः देशः इति विदेशः। तर्हि विशिष्टः देशः अर्थात् भारतदेशः। तर्हि अत्र भारतदेशे विविधानि तीर्थस्थानानि सन्ति, विविधानि मन्दिराणि सन्ति, विविधानि धामानि सन्ति। अतः तत्र तत्र देशाटनं कर्तव्यं, देशाटनं कर्तव्यं। कारणं देशाटनेन ज्ञानं भवति यत् परमात्मनः जगत् कीदृशं वर्तते। यदि भारतयात्रा न कर्तव्या आसीत् चेत् भगवत्पादैः किमर्थं कृता? आचार्यचरणैः श्रीमद्वल्लभाचार्येण तत्र श्रीमद्भागवत महापुराणस्य विविधानि पारायणानि कृतानि, 84 उपवेशनानि सन्ति, 84 बैठक। तर्हि 84 स्थानानि तादृशानि सन्ति यत्र आचार्यचरणाः श्रीमद्वल्लभाचार्याः उपविश्य भागवत्पारायणं कृतवन्तः। तर्हि एतेषां सर्वेषामपि महानुभावानां विचरणं किमर्थं वर्तते? तद् ज्ञातुं, तद् दर्शयितुं यत् परमात्मना यत् जगत् सृष्टमस्ति तत् जगत् उत्कृष्टमस्ति। सृष्टम् उत्कृष्टम्, उत्कृष्टमस्ति, बहु उत्तमं वर्तते। मनुष्येण यद् निर्मितं जगत् तत् काल्पनिकं जगत्, तद् उत्कृष्टं नास्ति। तत् जगत् कीदृशं वर्तते? भ्रामितं जगत्, अर्थात् भ्रमयुक्तं जगत् वर्तते। द्वितीयमत्र उक्तं स्वयं परमात्मा, स्वाश्रयम् इति अत्र शब्दे श्लोके एकः शब्दः अस्ति, स्वाश्रयम्, अर्थात् ईश्वरः स्वस्य आश्रयः वर्तते। अस्माभिः ईश्वरस्य आश्रयः स्वीकर्तव्यः भवति। ईश्वरः कस्यापि आश्रयं न स्वीकरोति, निजाश्रये भवति। श्रीमद्भागवत महापुराणे 12 स्कन्धः, 12 स्कन्धस्य किं नाम? आश्रयलीला। तर्हि आश्रयलीला नाम आश्रयः कतिविधः? आश्रयः त्रिविधः। जगदाश्रयः, जगदीशाश्रयः, स्वाश्रयः। भगवान् अस्ति स्वाश्रयः, अर्थात् स्वस्यैव आश्रयं स्वीकरोति। सः कदापि अन्यस्य आश्रयं न करोति। तेन किमपि सर्जनं कर्तव्यमस्ति चेत् सः गुणानामपि आश्रयं न करोति। कारणं परमात्मा तु गुणातीतः, ईश्वरः गुणातीतः। अर्थात् भगवान्
मायायाः आश्रयं न करोति, गुणानामपि आश्रयं न करोति इति कृत्वा स्वाश्रयः। पश्चात् उक्तं सदसद्विलक्षणम्। अत्र महत्वपूर्ण एकः शब्दः प्रदत्तः, सद् असत्। सत् अर्थात् स्थूलम्, असत् अर्थात् सूक्ष्मम्। स्थूलसूक्ष्मयोः वा स्थूलसूक्ष्माभ्याम् अपि ईश्वरीयतत्त्वं विलक्षणं वर्तते। ईश्वरः न स्थूलः न सूक्ष्मः। प्रश्नः भवति, ईश्वरः न स्थूलः न सूक्ष्मः, ब्रह्मतत्त्वं न स्थूलं न सूक्ष्मं, कारणम् एताभ्यां द्वाभ्यां विलक्षणं वर्तते। यथा महान्ति भूतानि भूतेषुच्चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम्। चतुश्लोकी भागवते तृतीयः अयं श्लोकः अत्र अनुसन्धेयः। तेन श्लोकेन ज्ञानं भविष्यति यत् परमात्मा सूक्ष्मातिसूक्ष्मः वर्तते। अर्थात् अत्र उक्तं ब्रह्मतत्त्वं विलक्षणं वर्तते, अर्थात् स्थूलमपि नास्ति सूक्ष्ममपि नास्ति। किमर्थं? स्थूलता एवं सूक्ष्मता कुत्र भवति? यत्र शरीरं भवति। कदाचित् शरीरं स्थूलं भवति, क्षीणं भवति चेत् सूक्ष्मं भवति। परमात्मा तु निरवयवः, अर्थात् अशरीरधारी। शरीरं गृहीत्वा आगच्छति इति तु तस्य लीला वर्तते, किन्तु परमात्मा देहयुक्तः नास्ति। देहयुक्तः नास्ति अर्थात् परमात्मा यदा शरीरं धारयति तदानीं तस्य परमात्मनः शरीरं पञ्चमहाभूतेभ्यः निर्मितं नास्ति, पञ्चमहाभूतैः निर्मितं नास्ति। पञ्चमहाभूतैः यद् निर्मितं भवति तत् कदाचित् स्थूलं भवति, तत् कदाचित् सूक्ष्मं भवति, किन्तु पञ्चमहाभूतेभ्यः यत् निर्मितं नास्ति तत्र स्थूलत्वमपि न भवति सूक्ष्मत्वमपि न भवति। इति कृत्वा परमात्मा निरवयवः। इति कृत्वा परमात्मा स्थूलसूक्ष्माभ्यां विलक्षणः। अत्र भगवत्पादाः कथयन्ति ब्रह्मतत्त्वं कीदृशं वर्तते। एतेषु सर्वेषु श्लोकेषु ब्रह्मतत्त्वस्य विशेषणानि सन्ति, ब्रह्मतत्त्वस्य वैशिष्ट्यं तत्र प्रदर्शितं वर्तते। यद् एतादृशं ब्रह्मतत्त्वं स्थूलसूक्ष्माभ्यां विलक्षणं ब्रह्मतत्त्वं, यद् ब्रह्मतत्त्वं स्वाश्रये एव तिष्ठति, तस्य ब्रह्मतत्त्वस्य सर्वेपि आश्रयं कुर्वन्ति, तद् ब्रह्मतत्त्वं कस्यापि आश्रयं न करोति। एवं प्रकारेण अत्र उक्तं वर्तते। पश्चात् अग्रे उक्तं निष्कलं निरुपमानवद्धियत्। निष्कलम् अर्थात् अवयवरहितं, निरवयवं, कलारहितं। सत्यनारायणस्य कथायां एकः प्रसङ्गः आगच्छति। यदा लीलावत्याः गृहे एका पुत्री भवति, सा पुत्री शनैः शनैः वर्धमाना वर्तते। कया रीत्या? तर्हि तत्र एका उपमा दत्ता वर्तते। शुक्लपक्षे यथा शशि, शुक्लपक्षे यथा चन्द्रमसः कलावृद्धिः भवति, तद्वत् सा कलावती दिने दिने वर्धमाना वर्तते। अर्थात् शरीरं प्रतिदिनं वृद्धिं गच्छति। कथनस्य तात्पर्यं, किन्तु षड्भावविकाराः सन्ति शरीरस्य। ब्रह्मणः भावविकाराः न सन्ति, शरीरस्य भावविकाराः सन्ति, जीवस्य भावविकाराः सन्ति। अस्ति, जायते, वर्धते, विपरिणमते, अपक्षीयते, विनश्यति इति षड्भावविकाराः सन्ति। तर्हि परमात्मनः ब्रह्मतत्त्वस्य यत् स्वरूपं वर्तते तत् स्वरूपं तु निष्कलं, निरवयवं, शरीररहितं, पंचमहाभूतेभ्यः भिन्नम्, एतादृशम् अखण्डम् एकं शरीरं वर्तते, एकं स्वरूपं वर्तते। खण्डितं नास्ति, अखण्डितं वर्तते। एवं प्रकारेण उक्तम्। अग्रे च अन्तिमम् एकं विशेषणं प्रदत्तं वर्तते, निरुपमानवत्। निरुपमानवत् अर्थात् अनुपमेयम्, उपमां दातुं न शक्यते। ब्रह्मतत्त्वं कीदृशमस्ति? तर्हि ब्रह्मतत्त्वम् एतादृशमस्ति इति न। अत्र तु विशेषणानि सन्ति सर्वेषामपि शब्दानां। ब्रह्मतत्त्वस्य अत्र विशेषणानि सन्ति, किन्तु ब्रह्मतत्त्वाय
उपमां दातुं न शक्यते इति कृत्वा उक्तं निरुपमम् अनुपमं वर्तते। यथा गगनं गगनाकारं सागरः सागरोपमः रामरावणयोर्युद्धं रामरावणयोरिव। यत्र उपमां दातुं न शक्यते तद् अनुपमं भवति। तदर्थम् अलङ्कारेषु एकः अलङ्कारः दर्शितः अनन्वय अलङ्कारः। अनन्वय अलङ्कारः अर्थात् उपमेयम् उपमानम् एकमेव भवति, तत्र भिन्नता न भवति। गगनं कीदृशं गगनम् इव, सागरः कीदृशः सागरः इव, रामरावणयोः युद्धं कीदृशं रामरावणयोः युद्धम् इव। अर्थात उपमां दातुं न शक्यते। यथा गुर्जरभाषायाम् उच्यते मा ते मा, मातुः उपमा नास्ति। यत् कीदृशी माता जननी जननी अस्ति इति उपमा अनन्वय अलङ्कारस्य उदाहरणरूपेण तत्र उक्तं वर्तते। तर्हि अत्रापि उक्तं यत् ब्रह्मतत्त्वं कीदृशं तर्हि उक्तं निरुपमानवत् अनुपमेयं, वस्तुतः इदं ब्रह्मतत्त्वं तादृशमस्ति। तर्हि एतस्य श्लोकस्य अस्माभिः एकः सामान्यः अर्थः ज्ञातः। इतोपि एतस्य श्लोकस्य कश्चिदेकः विशिष्टार्थः भवति। सर्वेषामपि पूज्यानां दादाजीचरणानाम् एकं वचनमासीत्। किं वचनमासीत्? न्यूनातिन्यूनरूपेण कस्यापि श्लोकस्य द्वौ अर्थौ भवतः, अधिकाधिकं बहवः अर्थाः भवन्ति, किन्तु द्वौ अर्थौ तु भवतः एव। एकः अर्थः भवति सामान्य अर्थः, द्वितीयः अर्थः भवति विशिष्ट अर्थः। पश्चात् तत्त्वार्थः, भावार्थः, अनुवादार्थः, तात्पर्यार्थः, एवं प्रकारेण विविधाः अर्थाः भवन्ति कस्यापि श्लोकस्य। तर्हि तद्वयम् अग्रे विचारयिष्यामः। अद्य एतावदलं। पुनरेकवारम् अस्माभिः द्वाभ्यां श्लोकाभ्यां सत्रमिदं भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।